ओम श्री गणेशाय नमः। अथ श्री संकटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना। यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं। ग्रहभूतार्दित्ते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना। यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं। ग्रहभूतार्दित्ते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीराम हृदयानन्द विपत्तौ शरणं तव
लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दित्ये घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दित्ये घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः
सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं। ग्रहभूतार्दित्ये घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजं। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं। ग्रहभूतार्दित्ये घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजं। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं। ग्रहभूतार्दित्ये घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः।
निहताखिल राक्षसाः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजं कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दित्ते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिल राक्षसाः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजं कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दित्ते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिल राक्षसाः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजं कपिराज प्रसन्नस्त्वं
शरणं तव रक्ष्य माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं। ग्रहभूतार्दित्ते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजं। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं। ग्रहभूतार्दित्ते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजं। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं। ग्रहभूतार्दित्ते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो
वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिल राक्षसाः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजं कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दित्ते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिल राक्षसाः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजं कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दित्ते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिल राक्षसाः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति
विमोचन महाभुजं कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दित्ते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजं कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दित्ते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजं कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दित्ते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्
विजितस्त्वयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीराम हृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु। येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना। यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दित्ते घोरे रणे राजभयेऽथवा। त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं। हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः। रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीराम हृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु। येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना। यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दित्ते घोरे रणे राजभयेऽथवा। त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं। हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः। रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीराम हृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु। येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना। यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्रे तां बुद्धिं
बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजं कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दित्ये घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजं कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दित्ये घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजं कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दित्ये घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः
रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना। यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं। ग्रहभूतार्दित्ये घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना। यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं। ग्रहभूतार्दित्ये घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना। यया लङ्का प्रविश्य त्वं
ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दित्ये घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तदबलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष्य माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दित्ये घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्